परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वरमन्वन्तरे कलियुगे प्रथमवादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रति श्रीशैलमहापुण्यक्षेत्रे समस्तदेवता गोब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यवहारिकचान्द्रमानेन स्वस्य श्री क्रोधिनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे चतुर्दश्यां वासरः वासरस्थौ स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणये गुणविशेषण विशिष्टायां शोभातीर्थौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडी परदेवता उद्दिश्य श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडी परदेवता प्रीत्यर्थं यथाशक्ति कवचार्कलकीलकपठन नवार्ण मंत्राष्टोत्तर शतजपरात्रि सूक्तपठन पूर्वकं श्रीदेवी सूक्तपठन नवार्ण मंत्राष्टोत्तर शतजपरहस्यत्रय पठनार्थं श्री सप्तशती चंडी सप्तशती मालामन्त्रराज पठनम् अन्योन्य ब्राह्मण सहायेन करिष्ये गुरुभ्यो नमः गं गणपतये नमः दुं दुर्गायै नमः क्षं क्षेत्रपालकाय नमः अपसर्पन्त ये भूता भुवि संस्थिताः ये भूता विद्यकर्तारस्तेन स्यन्तु शिवाज्ञया सुदर्शनदिश सर्वतो मा रक्ष रक्ष ततः कात्यायनी तंत्र प्रकारेण शापोद्धार उत्कीर्ण मंत्र जपं करिष्ये सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शान्ति शान्ति शान्तिः हा ऊहा ऊहा ॐ अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओहमन्नादो ओहमन्नादः अहग्गुश्लोककृतहग्गुश्लोककृतहग्गुश्लोककृत अहमस्मि प्रथमजारतास्य पूर्वं देवेभ्यो अमृतस्य ना भाजी यो मा ददाति स देवमा अहमन्नमन्नमदन्तमाद्मि अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतिः ॐ शान्ति शान्ति शान्तिः श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोगः ओं नमश्चण्डिकायै मार्कण्डेयमुवाच यद्गुह्यं परमं लोके सर्वरक्षाकरण्डुना यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रः सर्वभूतोपकारकं देव्यास्तकवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति पुष्पाण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिता प्रोक्ता नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निनादक्तमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चित् अशुभं ऋणसङ्कटे नापदं तस्य पश्यापि शोकदुःखभयन्न हि यैस्तु भक्त्या स्मृता नूनं तेषामृद्धिप्रदायते प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्रीगतसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणपूजिता नानाभरणशोभाढ्या नाना रत्नोपशोभिता दुष्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च वसदायुधम् परशुं भाषमेव च कुन्तायुधं त्रिशूलं च शार्ङ्ग्यायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीर्थं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भजवर्धिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणे रक्षबाला हीनैरुच्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी रक्षेतु दीत्यां कौमारी ईशान्यां शूलधारिणी
ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्तात् वैष्णवी तथा एवं दशजो रक्षेत् चामुण्डा शववाहना जया लेजागतस्थात् वितया स्थात् पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतनी रक्षे वामूर्धिं व्यवस्थिता मालाधरी ललाटेन भर्वो रक्षेत् यशस्विनी त्रिनेत्रा च भर्वोर्मध्ये यमकण्ठा जलाजगे शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपौलोकालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धादमुत्तरोष्ठे च जज्जिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षत कुमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चुबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली पृष्ठवंशे धनुर्धरी नीलग्रीवामयकण्ठे नलिकां नलकूपरी खड्गतारण्युभो स्कन्धो बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषुजा दखान् शूलेश्वरी रक्षेत् कुक्षो रक्षेन्नलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदयं ललिता देवी उदरे शूलधारिणी नाभिञ्चकामिनी रक्षेत् कुब्जं कुब्जेश्वरी तथा भूतनाथा च मेढ्रं च भूरूपैशवाजिनी खड्यां भगवती रक्षेत् जानुनी विद्यवासिनी जङ्घे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही तपादपृष्ठे वितौजसी पादाङ्गुलीश्वरी धरीत पादाधस्थलवासिनी नखां दंष्टाङ्कराली शकेशाञ्चैवोर्ध्वकेशिनी रोमगोपेषु गोपेरी त्वचं वागीश्वरी तथा रक्तमज्जामसामांसान्यस्थिमेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मकुटेश्वरी पद्मावती पद्मघोषे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानसमानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेर्महालक्ष्मीः भार्यां रक्षतु भैरवी मार्गं क्षेमकरे रक्षे विदया सर्वतस्थिता रक्षाहीनं यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यजेच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभस्य विदयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मध्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तव भवेत् पूज्यः कवचेनावृतः पुमान् यदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेद्वर्षशतं साग्रमपमृत्युविभज्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं वापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला ढाकिनी शाकिनी तथा अन्तरिक्षजराघोरा डाकिन्यस्य महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदितं स्थिते मानोन्नतिर्भवेद्राज्ञस्थेजो वृद्धिकरं परं यशसा वर्धते सोऽभिकीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा च कवचं पुरा यावद्भूमण्डलं दत्ते सशैलवरकाननं तावत्तिष्ठति मेदिन्यां सन्ततिपुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः देव्या कवचं जगदम्बात्पणमस्तु अस्य श्रीअर्कलास्तोत्रमन्त्रस्य विष्णुऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता मन्त्रोदिता देव्यो बीजं नवान्नो मन्त्रशक्तिः श्रीसप्तशती मन्त्रस्तत्तं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री मधुकैटव विद्रा विविधात्व वरदे नमः रूपं देहि जयन्ती यशो देहि द्विषो देहि महिषासुरनन्दास विधात्रि वरदे नमः रूपं देहि जयन्ती यशो देहि द्विषो देहि वन्दो वन्दिताङ्घ्रिये देवि देवि सौभाग्यदायिनी रूपं देहि जयन्ती यशो देहि द्विषो देहि रक्तबीजवते देवि चण्डमुण्डविनाशिनी रूपं देहि जयन्ती यशो देहि द्विषो देहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी
रूपं देहि जयं देहि यशो देहि द्विषो देहि लतेभ्यः सर्वदा भक्त्या चण्डिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि द्विषो देहि चण्डिके सततं ये त्वा मज्जयन्ति भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो देहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखं रूपं देहि जयं देहि यशो देहि द्विषो देहि विधेहि द्विषदां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो देहि विधेहि देवि कल्याणं विधेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो देहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं मां कुरु रूपं देहि जयं देहि यशो देहि द्विषो देहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि द्विषो देहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो देहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या तदाम्बिके यशो देहि द्विषो देहि हिमाचलसुतानाथ पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो देहि सुरासुरशिरोदत्तनिर्घुष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो देहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्विषो देहि देवी प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो देहि देवी भक्तजनोत्तामदत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो देहि पत्रीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सतु सप्तशती संख्यावरमाप्नोति सम्पदः जय जय श्री मार्कण्डेय पुराणे सामन्यगे मन्वन्तरे ओं देव्यार्गलास्तोत्रं जगदम्बार्पणमस्तु अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता मन्त्रोजिता देव्यो बीजं नवान्नो मन्त्रशक्तिः श्रीसप्तशती मन्त्रस्तत्तं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन ओं नमश्चण्डिकायै ऋषिर्वाच विशुद्धज्ञानदेहाय त्रिवेदी ज्ञानचक्षुषे श्रेयप्राप्तनिमित्ताय नमः सौभार्थधारिणे सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकं सोऽभिक्षेममवाप्नोति सततं व्याप्य तत्परः सिद्ध्यञ्जुञ्जाननादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेन सर्वमुच्चाटनादिकं समग्राण्यपि चेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु गुप्तञ्जकारसः समाप्त्यन्न पुण्यस्य तां यदा वह्नियन्त्रणा सोऽभिक्षेममवाप्नोति सर्वमेव संशयः पृष्ठायां वा चतुर्दश्यामष्टं यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति यत्थमरूपेण कीलेन महादेवेन कीलितं योनिष्कीनां विधायीनां नित्यं जपति सस्फुटं ससिद्धः सगणस्वोऽपि गन्धर्वो जायते न चैवाप्यनदस्तस्य भयं पापयितायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत य कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादिदयत्किञ्चिद्दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रामि ततः प्रारभ्यमेव ततो ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षस्तूयते साधकिञ्जनैः भगवत्या कीलकं जगदम्बार्पणमस्तु या धूम्रेक्षणचण्डमुण्डदमनीया रक्तबीजाशनी या शुम्भादिनिशुम्भदैत्यदमनी या सिद्धलक्ष्मी परा सा चण्डी नवकोटिशक्तिसहिता मां पातु विश्वेश्वरी मातर्मे मधुकैटभग्निमहिष प्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनवदे हे चण्डमुण्डार्दिनी निःशेषीकृतरक्तबीजदनुजे नित्ये निशुम्भावहे शुम्भध्वंसिनि संहरासुदिरितं दुर्गे नमस्तेऽम्बिके ओं रात्रीति सूक्तस्य कुशकर्षिः गायत्री छन्दः रात्रिर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठादौ जपे विनियोगः ओं रात्रि यक्षदायति पुरुत्रा देव्याक्षभिः विश्वा अधिश्रियोदिता पूर्वप्रा अमर्त्या निवतो देव्यो
उद्वताः ज्योतिषा बाधते तमः निरस्वसारमस्तु तोषसम् देव्या यदि अपेदुहासते तमः सा नो अद्य यस्या वयं नितेयामन्नविक्ष्महि वृक्षेण वसतिं वयः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणः निस्येदासश्चिदद्धिनः यावया वृक्ष्या अमृकम् यवयस्ते नमोऽन्ये अथानः सुतरा भव उपापापे विशद्दवकृष्टं यज्ञमस्थिता उषारणे वायातया उपाते गायिवाकरं वृणीष्वदुहितद्दिवः रात्रिस्थोमन्न जिज्ञुषे रात्रिसूक्तं जगदम्बार्पणमस्तु रूपाणि त्रैलोक्ये विचरन्ति ते ददाभो अनामिकाभ्यां नमः खड्गशूलगदादीनि शास्त्राणि देम्बिके करपल्लवसङ्गीनि तेरस्मान् सर्वतः श्रीकृताभ्यां नमः सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयेभ्यस्त्रायिनो दुर्गे देव नमोऽस्तुते कर्दलगर्भुष्टाभ्यां नमः ओं गणिशूलने घोरागदिने चिक्रणि तदा शिङ्किनी जाबिनी बाणभुषण्डी परिगायुधः नमः ओं वायुवाय गर्गे निजाम्बिके कण्पासने नपाय गादभ्यानि सेविजाय स्वाहा ओं ज्ञानप्रतिज्ञानिरण्डिके दक्षरचने ब्राह्मणेनात्मसोलस्य उत्तरस्यान्तदेश्वरी शिखायैव षडो रूपाणि त्रैलोक्ये विचरन्ति ते यानि चाद्यर्थघोराणि तैरच्चास्वां दुरवो अवचायहुं शूलगदादीनि यानि शास्त्राणि जम्बिके करपल्लवसङ्गीनि तैरस्मान् दत्तसर्वतः नेत्रत्रयायोषधु सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते अस्त्राजलोवडु ॐ बोधस्वरोदिग्बन्धः खड्गं चक्रधरेषु चापपरिकां सोलम्बुशुण्डीं शिरः शङ्खं सन्धरतीं करैस्तृणयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पादशिखां शैवे महाकालिकां यामस्तौत्सविते हरौ कमलगो मधुं कैडभं अक्षस्त्रक्परशो कुण्डिका दण्डं शक्तिमसिञ्च जन्मजलजं घण्टां सुराभागं सोलम्बासदर्शने चतुर्दें हस्तैः प्रबालप्रभां सेवेजर्वर्धिनी महालक्ष्मीं शूलानि शङ्खमुसले चक्रन्दनुस्सायकं हस्ताब्जैर्दधतीं घनान्तबिलसच्छीनां पृथ्वीतत्त्वात्मिकायै चक्री परमेश्वरी देव्यै नमः कण्ठं परिकल्पयामि आकाशतत्त्वात्मिकायै पुष्पं परिकल्पयामि वायुस्तत्त्वात्मिकायै धूपं परिकल्पयामि तेजस्तत्त्वात्मिकायै दीपं परिकल्पयामि अमृततत्त्वात्मिकायै अमृतदेवं परिकल्पयामि सर्वतत्त्वात्मिकायै सर्वभूतानि सकलपचारपूजां परिकल्पयामि गुरुब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम नस्य श्री सप्तशती प्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री महाकाली देवता रक्तजन्तिका बीजं नन्दाशक्तिः अग्निस्तत्त्वं ऋग्वेदस्य रूपं श्री महाकाली प्रीत्यर्थे जपे विनियोगः खड्गं चक्रगदेषु चापपरिखान् सोलम्बुशुण्डीं शिरः शङ्खं सन्धतीं करैस्तृणयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्सविते हरौ कमलजो हन्तुं मधुं कैटभं नमश्चण्डिकायै ओम ऐं मार्कण्डेय उवाच सावर्णिसूर्यतनयोजो मनुकद्यतेष्टमः निशामयितदुत्पत्तिं विस्तरात् यततो मम महामायानुभवेन यथा मन्वन्तनाधिपः स बभूव महाभागहस्तावर्णिस्तनयोरवेः सारोचिषेन्द्रे पूर्वं चैत्रवंशसमुद्भवः सुरतो नाम राजा भूस्तमस्ते क्षितिमण्डले तस्य पालितस्सम्यप्रदा पुत्रानिवौरसान् बभूवशत्रवोस्तदा तस्य तैरवोद्युद्धम् अतिप्रबलदण्डिनः नो निर्विशतैर्युद्धे कोलाविध्वंसविच्छितः अतः सवर्णमाशादिभो भवतु आक्रान्तस्य महाभागः स्थिस्तदा प्रबलारिभिः
तत्रापि स्वपने ततो मृगयां याजे स्मृतस्वां यशभूपतिः एकाकी हयमारुह्याजहानं वनं अत्रास्त्रमद्राक्षिद्विधिवर्यसमेतसः प्रशान्तस्वापदाकीर्णं शिष्योपशोभितं तस्थौ कञ्चित् सकालं च मृणा तेन सत्कृतः इतश्चेतस्य वज्रं तस्मिन् मन्वराश्रिये शोचन्ते तत्राहमत्वा कृष्टचेतरः मत्पूर्वैः पालितं घोरं मया हीनं परं हि तत् मद्भक्तैस्तैरसद्धर्मतः पाल्यतेन वा न जाने सप्रदानोमि सोरहस्ति सदामतः मम वैरिवसंज्ञातः कान् भोगान् उपलप्स्यते एवमानुगतां नित्यं प्रसादनभोजनैः अनिवृत्तिं द्रवञ्जकुर्वञ्जन्यमहीवृताम् असंयज्ञै शैलैस्ते कुर्वद्भिः सततं एवं कञ्चिदेनाथीं घोषो गमिष्यति एतच्चान्नित्सतं चिन्तयामास पार्थिवः अत्र विप्राश्रमाभाष्य वैश्यमेकं ददृशः तपुरुषकस्त्वं भूयितुश्चागमनेस्त्रकः स्वशोकिव कस्मात्त्वं दुर्मन यवलक्ष्यसे इत्यागन्यवचितस्य भूते प्रणयोदितं प्रत्युवाचतं वैश्यः प्रस्यया वर्णतोन्द्रमं वैश्यववाच समाधिर्नां वैश्योः उत्पन्नो धरणाङ्कुले पुत्रदारे निरतश्चादलो बाधसाधुभिः विहीन च पुत्र हृदारे पुत्राराधाय वेदनं वनमभ्यागतो दुग्धिनस्तस्याप्तबन्धुभिः सोऽहं न वेद पुत्राणां कुशलात्मकां प्रवृत्तिं स्वजनानां चदाराणां तत्र संस्थितः किन्न तेषां गृहे क्षेम अक्षेमं किन्न साम्प्रतं कथं ते किन्न सद्वृत्ता दुर्वृत्ता किन्न मे सुधाः राजोवाच येन लस्तो भवाल्लब्धैः पुत्रदारादिवृद्धरैः तेष किं भवत्स्यहं बध्नाति मानसं वैश्यववाच एवमेति तदा प्राह भवान् अस्मद्गतमजः किं करोमि न बध्नाति मम निष्ठिरतां मनः एत्सञ्च पितृस्नेहं धनलब्धे निराकृतः अतिस्वजनार्दञ्च आर्दिते स्वमेव नः इमे तन्नाभिजानाभिजानन् विमहामते यत्रैव प्रवणं चित्तं विघ्नेषु बन्धुषो तेषां कृते मे निःश्वासो धर्मनश्च जयायते करोमि किं मनः ते स्वप्रीतिसुनिष्ठिरं मार्कण्डेयो वाचा ततस्तोऽसौ विप्रातं मुनिं समुपस्थितौ सत्तमः कृत्वा तु यदा न्यायं यदा अर्हन्तेन संविधम् उपविष्टा कदा काश्चिच्चक्रुतर्वैश्यपार्थिवो राजोवाच भगवंस्त्वामहं पृष्टुम् इच्छामि एकं वद सततत् दुःखायन्मे मनसाचित्तायत्तां विना मम त्वङ्गजराज्यस्य राज्याङ्गेष्वग्रेशपि ज्ञानतोपि यदाज्यस्य किमे तन्मुनि सत्तम अयञ्चकृतपुत्र यद्दारेर्बुच्चै च जोचितः सज्जनेत्र सन्ध्यक्तः तेषु गर्ति तदाप्यति एवमेष तदाहिंसादावप्यत्यन्तौ दुष्टदोषो विषयमत्वा कृष्टमानसौ तत्किमेतन्महाभागायन्मोहो जानिनोरपि ममास्य भवत्यै विवेकानन्दस्य मूढता ऋषिर्वाचा ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा याति जैवं पृथक् पृथक् दिवान्दा प्राणिनि केचिद्रात्राबन्धास्ततापरे केचिद्दिवा तदा रात्रोपानिनस्तुल्यदृष्टयः ज्ञानिरमणिनः सत्यं किन्तु तेन हि केवलं यतो हि जाननः सर्वे पशुपक्षे मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां यत्तेषां तुल्यमन्यत्तदोभयोः ज्ञाने विशद्वश्येतान् पतङ्गा चावचञ्चसो क्षणमोक्षादृतान् मोहात् पिज्यमानान् पिक्षुदा मानुषा मानुषव्यग्रासाभिलाषा तान् प्रति लाभात् प्रत्युपकारान्वेतान् किन्न पश्यसि तदा विमुदा कर्ते मोहकर्ते निपायताः महामाया प्रभावरिणं तारहितकारण तन्नात्र सुजकार्योजगनिद्रा जगत्पतेः महामाया रेचैतया सम्मोहिते जगतो ज्ञानिनां विजेतांसि देवी भगवती सा बलादात्मस्य मोहाय महामाया प्रयच्छति तया विस्तृतिदेवित्वं जगते चराचरं एषा प्रसन्ना वरदानॄणां भक्तिमुक्तये सा विद्या परमा मुक्तर्हेतुभूता सनातनी संसारबन्धहेतुश्चासेव सर्वे स्तरे स्तरी राजोवाच भगवन् काहि सा देवी महामायातियां भवान् ब्रवीतिकर्मुत्तमा सा कर्माश्च किन्दुजा यत्सर्वं श्रोतुमिच्छामि तत्त्व ब्रह्मविदामरा ऋषिर्वाच नित्येव सा जगन्मूर्तितया सर्वमिदं ततं तथापि तत् समुत्पत्तिर्बहुधा श्रूयता मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्ने तथा लोके सा नित्याभिभ्रीयते योगनिद्राविदा विष्णुजगत्याकारणीकृते आस्तीर्षिकल्पान्ते भगवान् प्रभुः तदात्मावसरो घोरो विख्यातमुदगैटभो विष्णोः विष्णु ब्रह्मा प्रजापति दृष्ट्वा तावसरोचोग्रप्रसुप्तं जनार्दनं दृष्टावयोग निद्रां दामेकाग्रहृदये स्थितः विबोधनार्थे हरिहरनेर्दकृतालयां विश्वेस्त्रिं जगद्धात्रिं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णु अतलं देशप्रभुः ब्रह्मोवाच तं स्वाहा त्वं स्वदा त्वं हि वषट्कारस्वरात्मिका स्वधा त्वमक्षरी नित्यतिदा मात्रात्मिका सदा अर्धमात्रा सता नित्यायान्युच्चार्य विशेषतः त्वमेव संध्या सावित्री तं भैरजन्यपरा तयि तद्धार्यते विश्वं तयि तत्सृजते जगत् तयि तत्सृजते संचेत सर्वदा विसृष्टोषितरूपाजबालने तदा संहृतरूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महातुरी विकृतिस्व हि सर्वस्यागुणत्रयी विभावनी कालरात्रिर्महारात्रिर्महारात्रिशिधारणा तं स्त्री तं स्त्री तं ह्रीं तं बुद्धिर्बोधलक्षणा लज्जापुष्टि तदा तुजं दान्तिः शान्तिरेव च गर्गिनी सूरुणी घोरागदिनी चक्रणीतना शिङ्किनी चाभिरीबाणभुशिङ्गी परिगायिता सौम्या संयतरेश संयेभ्यस्तरिसुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्चिकिञ्चित् कच्चित् वस्तु सरसद्वाकिलात्मके तस्य सर्वस्य या शक्तिः सात्वं सूयेया या
जगत शोभनिद्रावसन्निधः कस्त्वां स्तोतुमिहेस्तरः विष्णुस्थिरीरकरणमहमीशानेव च कालिदास्तयेतो तस्पन्दस्तोतं शक्तिमान् भवेत् सात्वमित्तं प्रभावैः शैरुदारैः दिवसंसुदा मोहयेतो दुरादर्शावसरो मुदुकैटभौ प्रभो जञ्जये त्वामि नीतामच्युतो लगो भवतश्च क्रीतामश्याहं तु मेतो महासरो ऋषिर्वाचा यं स्तुता तदा देवी तामसि तत्र वेदसा विष्णोः प्रबोधनाय निहन्तं मुदुकैटभौ देवी स्तदोरसः दिग्मेदर्शने तस्थौ जगन्नाथया मुक्तो जनार्दनः एकात्मे श्रीनाथः साधुरुषेचतौ वधुकैटवधुरात्मन अतिवीर्य पराक्रमौ क्रोधरक्षेशनावत्तुं ब्रह्मानुजनजोत्तमो तमुत्थाय तदस्ताभ्यान्विदे भगवान् गर्हि पंचभरदस्त्राणि बाहुपठनो विभुः तावप्यदबलोन्मत्तो महामाजाभिमोहितो उक्तवन्तो बृहस्पत्तो वृतामिति केशवो श्रीभगवानुवाच भवेतामद्यमे तुष्टमो मध्यावभावसि कमन्येन वर्णात्रयातावध्यवृतं मम ऋषिर्वाच वञ्चिताभ्यां तदा सर्वमापोमयं जगतो विलोक्यताभ्याङ्गैतो भगवान् कमलेक्षणः आवाञ्जहिनीन्द्रो विसर्लेन परिप्लुता ऋषिर्वाचा तदेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रवैच्छिन्ने जगनी सरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्कृता स्वयं प्रभावमस्या देव्यास्तु भूयस्तृणवदामिति ऐं ओं श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमः श्रीजगदम्बार्पणमस्तु ओं नमश्चिन् कुण्डिकां गन्धं शक्तिमसिञ्च जन्मजलजं गन्धां सुनाभाजनं सोलम्बासदर्शनीमस्ते प्रभालप्रभां सेवे शैरभवर्तिनीमिह महालक्ष्मीं सरोजस्थिताम् श्रीवाचा देवाश्रमभूतित्वं पूर्णं कृशतमुरा भैषेश्वराणां देवानां जपरान्तरे त्रासुरैर्महावीरैर्देवसैन्यं पराजितं देवानन्दरो महिषासुरः स्कृतिकथा त्रेत्तेषु गरुडध्वजौ यदा मृत्युञ्जयो स्तोत्रन्महिषा दुर्जेषितं त्रशाकरयामा दुर्देवा भवेस्त्रौ वीर्येन्द्राग्निलिं नमस्य वर्णस्य च अन्येषां चाधिकारान् स्वयमेवातिष्ठति अर्कानिरा कृता सर्वे तेन देवगणा भुवि विचरन्ति यदा मृत्यामहिर्येन विनात्मना एतद्भक्तैः सर्वमरान् विजेषितं शरणं गोप्रसन्नास्मपतस्य शिवचिन्तितां यत्थं निशम्य देवानां बचामि मधुसूदनः चकारकोपं सम्पुच्चावृति कुटिलाननो ततोऽधिको पूर्णश्च चित्रणो वदनाततः नित्यग्रामः तेज ब्रह्मणश्चक्रस्य च अन्येषां चैव देवानां चक्रादीनं शरीरतः निर्गतं समर्थयं गच्छता अतिवदीजलं उपरोधम् अदृष्टेजुराजत्राजाला व्याप्तिगन्धरम् अतलं तत्र तेजः सर्वदेव शरीरम् एकस्तं तदवो नारयत्लहत्रियन्दुज यदवोच्छां भवन्ते जः तेनाजा तन्मुखं यां येन चा भवन्ते सा भागो विष्णुतेज वाणिजुङ्गोतम्बस्तेषावः ब्रह्मणस्ते सा भगुजुङ्गुल्योर्गदेश वसुनाञ्जकराङ्गुशोभेरण जनासिका तस्याः कुन्दा सिंहोना प्राजा भक्त्यनिदेश नयनतदा भावगदेशाम् संध्या श्रवणामल्लस्य च अन्येषां देवानां जम्बुवस्तेषां अतः समस्तदेवानां तेजोरा समत्वः तां विलोकनामेषाः सोलं सोलाधिनिष्कृष्य ततो ते क्षेपनाथदृक् चक्रं दत्तवान् पृष्ठः समुत्पाद्य स्वचक्रः शङ्खवर्णस्सिद्धं ततो ते सेहुदानः मारुतो दत्तमः शापम्बाणपूर्णितदेशति वज्रमिन्द्रसमुत्पाद्य गुलिसादमराधिपः ततो तस्य द्राक्षो घण्टा महिलामदान्यजान् अन्नदन्नान्यमोदन्तं वासं शाम्भवतिर्तलौ रामतीर्थार्धमालं ब्रह्मागमण्डलौ मस्तरोमुखुपेषु निजिरस्मिन्दिवाकरः कालस्य तत्त्वान् कद्धुं तस्य चर्मच निर्बलं क्षीरोदस्सामलं राजरे तदाम्बरे चूडामणि तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं तेजोनां नरोबाहुषो नपुरोत्तमम् अङ्गुलीकरत्नानि समस्तास्मकुलिषु च विश्वकर्मा ततो देशेवसंशाति निर्मलं वस्त्राण्यनेकरूपाणिता भेद्यं सुनोजनम् अम्लानपङ्कजां मालां सरस्वतीरामराम् अरजलजसेवङ्गं जातिशोभनं हिमवान् बाहुं सिंहो रत्नानि विधानि च यदावशून्यं सुरजापानमात्रं धनाधिपः आगारं ददयस्य दत्तेय पृथिवीमाम् अन्ये पुरुषैर्देवीं पुष्णैरायुधैस्तथा समान्विताः सम्मुहुर्मुः तस्यानादेन गुरुणापुष्टमापुरुतनमः अमाहितादिन सुप्नः चक्षुः सकला लोकाः समुद्रशिखाम्बरे यथानवजना जलो सकला समीद्राः ये जीवाचमुद्रसंहार्यं तुष्टुपर्मन् यश्चैनं व्यक्तिनम्रात्मूर्तयः तुष्टासमस्तं संशब्दलोकमुरारयः अन्नत्तायो जिन्नास्ति समुद्रसृदायिनाः आकिमेदापाशमेनान्द्रः अभेदामतं षड्ब्रह्मशरीरः सतदर्शतो देवीं व्याप्तलोकत्रयान्विता पातात्मन्त्यानतमङ्गिरडो लिखिताम्बरां शोभिताय पातालां धनुर्जान् स्त्वनेनतां यजोपस्त्रेण समन्तान् प्रशंसिताम् अथ प्रवृत्ते युद्धं दया देव्यासरत्वजां स्त्रासेकूता मुक्तिरादिविद्दिगन्धरं महिषासुरजैनानि चिच्चराज्यमहासुरः युधे चामरश्चान्ये चतुरङ्गबलान्वितः तथानामैर्यजद्भृतग्राज्यमहासुरः अयोध्यतायिनानन्दहस्त्रेणमहाहुः पञ्चाशद्विष्णुमहासुरः ऐदानुयुधेरणे यजगासहस्रौ अनेके परिवारतः ततो रथानां गोट्याजात
पंचाशे युद्धे संयुगे तत्र रथानां परिवारतः अन्ये तत्र रथना हेरुदाः युद्धे संयुगे देव्याः तत्र महासुराः कोटिकोटिसहस्रेषु रथानां दन्धनां तथा हयानां च वृतो तत्र भून्महिषाद्रः कमरेर्बिन्दि बालैश्च शक्तिभिर्मुसलैस्तदा युद्धे संयुगे देव्या कट्के परशुपतिः केचिदिच्छुवश्चित्ते केचित् पायसां तथा परे देवीं कट्कप्रहारैस्तुतेतां हन्तम्रचक्रमुः सावि देवी तस्तानस्त्राणि चण्डिका लेलेव प्रतिच्छेदने अनाहिष्टाना देवी स्तुयमाना सरसभिः उमोचांसृदेहेषु स्त्राण्यस्त्राणि श्री स्वभिवृद्धोतु सतो देव्या वाहनकेसरी हजारासुरसैन्येषु वनेषु भूतासनः निःशेषान्मो जय्यान् संयुज्यमानारण्यम्बिका तयैव सन्ध्यः सम्भूता गणा सत्सहस्राः विविधस्ते परस्फुर्बिन्दुबालाधिपतिशेः नाशयन्तौ सर्गणान् देवी शक्तपब्रुमुदाः अवारेण प्रधान् गणाः शङ्करदापरे मृदङ्गांश तथैवान्यस्मिन् तत्तमहोत्सवे अदो देवी त्रिशूलेनागर्या शक्तिरुटिभिः पारयामास देवान्यान् घण्टान् श्रीमोहितान् अजरान्मुखभाषेण बद्ध्वा चान्यान् लकर्यतु केचित् कृता कृतास्ते श्रीकर्यपाधेतनापरे विपोदितान् निपातेन घर्या बहुशेरते एमुच्च केचित् दुरुम्बसेन प्रसम्मताः केचिन् निपतिता भूमोभिर्ना स्वरेण पठसि निरन्तराश्चरौघेन कृता केचित् त्रणाजरे शयनान् कैर्णेन प्राणान्मुजो शिरसार्दनाः येषान्यत्मावचन्नाचन्नग्रीवा तदापरे शराशुवेतरण्येषान्येमद्यविदारताः विच्छिन्नजङ्गास्तपरे वेतुर्यां महासराः एकभुवाचरणाः केचित् देव्या कृताकृताः छिन्नेऽपि चान्ये जलसे पतिता पुनरुत्थिताः कबन्धायुर्देव्या गृहीतप्रमायुधाः नरधुत्तापरे तत्र युद्धे दुरीलया कृताः कबन्धाजन्नसरसाः कप्यशक्तिबाणयः तिष्ठतिष्ठेज वसन्तो देवी मन्ये महासराः वायुदेरनागास्ते अजरैश्च वसन्तरा अगम्यासा भव तत्र यत्रा भव समाहरणः शृणितौगा महानद्यः सद्यस्तत्र वृषस्त्रुवः मध्ये सहस्रसंज्ञस्यपार्णाद्रमाजिनां जनेन तन्महासैन्यम् अजरानन्ददाम्बिका इन्द्रियच्छयं यदावग्नितुर्णदार महाजयं हसजमो महानाहृतं तदगेजरः शरीरेभ्यो मरारेण मसोनि विविचन्वति देव्या गणेशस्तत्र कृतं युद्धं तदाश्रैः यतैषां तु देवा पुष्पवृष्टिमुचोदिभिः श्रीमार्कण्डेयपुराणे सावर्णिकेमन्वन्द्रे देवी माहात्म्ये द्वितीया जगदम्बार्पणवस्तु ओं नमश्चण्डिकायै ऋषिर्वाचा निखञ्जमानं तत्सैन्यवलोक्य महासुरः हेनानीच्छिद्रुकवयो योद्धमदाम्बिका सदेवीं सर्ववर्षेण वर्षसमरेश्वरः यदा मेरुगिरिशृङ्गं दोजवर्षेण दोजितः कस्यचित्वा ततो देवीलेलवैजरत्क्रान् जगानन्तरगान् वानैर्यन्तारं चैवाजिनां इच्छाज्योतिषं साध्यमुचितं दिव्यानजपगात्रचिन्नसन्मानमासुकैः सच्चिन्नन्मा व्रतोहतास्वरसारथिः अभ्यदावतां देवीं कल्प्यधर्मधरोधरः सिंहमाहत्य खड्गेन कृष्णधारेण मूर्तनि आजगानभुजे शव्ये देवीमप्यते वेगवान् तस्यात् कड्गोभुजं प्राप्य भपालनृपनन्दनः ततो जग्रः सोलं सा कोपादरणलोचनः चिचे जाज्यजमानं तेजो विवामरान् दृष्टा तथा तत्सोलं देवी सोलं मुञ्जिता तेन दच्छतानि तं सोलं सचमहान्द्रः हते तस्मिन् महावीर्ये महिषिमुपतो राजगामगजारुणतमशेषात्नः शोभशक्तिमोचादा देव्यास्तामभिघातुम् ओङ्कारामहतुं भूमुपादयामासनप्रभाम् अग्नामशक्तिर्निवदितां सृष्टा कृतसम्बन्धिनः नित्यवदामरसोलं बाणे सर्वसाजनतु ततसिंहसमुत्पत्त्या गजकुम्भान्तरशितः वायुद्धेन विधेत्तेनोच्यतिसारिण विद्यमानो ततस्तु तस्मान्नागन्महीङ्गतौ हीलाते समुद्रप्रहारहितारणैः ततो वेवात् किमुत्पत्त्या निपत्तु च मृगारिण परब्रहामरसप्रतकृतम् उदग्रश्च देव्यां सदा उट्टादिभिरतः कन्तमुषितलैः शिवकरालच निपायितः दिव्ये कृतागता पातैश्वर्णयामास्तोत्रं हस्तकम्पिण्डबालेन बाणे ताम्रदान्तकम् नेत्राचित्रशौलेन परमेश्वरी वेलालस्वासिनाकाय पातयामास वैद्रः वृद्धसुन्दर्मुखं जपोसरे निन्नेमट्यं यावन् सञ्चीमानितुसंयमीशान्तरः मायुजैरस्तरूपे सदास्यामास्तान् आंचित्तण्डप्रहारेण कुरक्षय विदतापरान् लाङ्गुलतानि ताञ्चान् शृङ्गाभ्यां चिवतानितान् वेगेन कांसितरन्नादेन ब्रह्मणेन च निःशेषपोनेनान्यान् वारयामासपुतले निपात्यप्रपदानीकमभ्यतां रजोदरः संहुमन्तु महादेवः गोपञ्चकृतितोऽम्बिका शोभिगोपाल महावीर्यः कोरक्षन्नमहीदनः शृङ्गाभ्यामरोतानुच्चां चक्षेव जननादज वेगपरमणभिक्षुन् अहीतस्य विशीर्यत लाङ्गोलेहनः तच्चाभ्युपलावयामः सर्वतः ततसङ्गविभिन्नश्च खण्डं खण्डं निजर्गणाः भाषानिनः तासनिपेतन्नवसोजनाः इति क्रोधं चण्डिकाकोपं तत्त्वता यदनागुरु साक्षित्वातस्य वैपासन्दमहाद्रुम् अत्याजमायचन्द्रमहामृते ततसिंहभवत्तस्य यावत्तस्याम्बिकाधरः चनतिदात्पुरः खड्गपाणिरत्रचता अत एवासुरं देवी चिच्चेरसानिकैः तं खड्गचर्मणा सार्धतस्सो भून्महागजः परिणितमहासुहुन्तं जगर्देवी खड्गे निरकुण्ठता ततो महासुरो भोजो माहिषमुपरासितः तदेव क्षोभयामास त्रैलोक्यं सचराचरम् अत कृत्ताजगन्माता चण्डिका पानमुत्तमं पापौ पुनः पुनश्चैव जहासारणलोचना ननदासुरस्य विबलवीर्यमदोत्ततः यजानाभ्यां जित्यव चण्डिका मृतिभूधरान् आयुधान् प्रीतां स्तेना चोरयन्ति शिरोत्करैः वायुधं मदोत्ततमुखराङ्गाकुलाचलं देव्यवाचा
गर्ज गर्ज क्षण मया त्वय क्षेत्र भगवतीदेवता रुद्रवाचा एवं मुक्तासमुत्यासारूढ़ महाद्रम वाजेन जंते शूलेन नृताड़ितम अतस्वदाक्रांततया निमुखांतना अर्धनिर्जनानि एवादि दिव्या वीर्येण समृतः अर्धदिष्कान्त एवासो युज्यमानो महाद्रः यया महाजनानि वायनः अतो आहाकृतं सर्वं दैत्यसैन्यन्ननायतत् हरलञ्जपरञ्जित् मोसकला देवतागणाः तुष्टुपुस्तां गणानि महर्षिभिः जगुर्गन्धर्वसु सप्तरोगणाः मार्कण्डेयपुराणे देवी महादेव तृतीया जगदम्बार्पणमस्तु तातुष्टो प्रणतन्मशिरोदरं स्वावाद्यफलगोत्मजाहृदेहाः देव्यायया तदवेदं जगदात्मजित्या निःशेषदेवी निशक्तिसमूहमूर्त्या संविगामगलदेहो वृषभज्जं भक्त्यानता स्मृतदाति समानिशानः भगवानन्दो ब्रह्मा हरश्च निर्भक्तबलं बलं च साचण्डिकालजगत्परिपालनाय करोतु अस्त्रे स्वयं दुर्गणां भवने आत्मनां हृदयां हृदयगवते दत्तां सदां जनप्रभस्य लज्जाकान्तं प्रभुपालयेमि स्वं यं वर्णयामतो जगदादिभूरि एक समस्त जगतां देवी त्रिगी भगवती भगवानाय वार्तासि सर्वजितां परमार्थहन्त्री मेधासि देवी दुर्गासि दुर्गभवसा भवसागर नूरसंगा